चंडीश्वराय नमः। चंडीश्वरमावाहयामि। नमः शिवाय। भृंगीश्वराय नमः। भृंगीमावाहयामि। शिवाय नमः। वीरभद्राय नमः। वीराजनाय नमः। मधुपर्कं समर्पयामि। हरिं ओं नमः शिवाय नमः। मधुपर्कं समर्पयामि। हरिं ओं नमः शिवाय नमः। शुद्धोदकेन स्नापयामि। रुद्राभिषेकं करिष्यास्य श्रीरुद्रस्य महादेवानुग्रहार्थमुद्राभिषेके विनियोगः सकलस्य ईश्वर सर्वदानं रामदेवाय नमः। ज्येष्ठाय नमः। श्रेष्ठाय नमः। रुद्राय नमः। कालाय नमः। कलविकरणाय नमः। बलविकरणाय नमः। बलाय नमः। बलप्रदानाय नमः। सर्वभूतमनाय नमः। ब्रह्मणाय नमः। घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः शमे रामरुद्रत्वस्यैषाः जन्मेनातिरोहति आदित्यवर्णं तमस्तु बाले सर्वाणि लोकानि विचित्यधीरः नामानि कृत्वा भगवदनिदास्ते दातापुरस्ताद्यमुदाजहार चक्रं ब्राह्मं जनयन्तः देवाग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्मदे हरीश्चरे लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाः अहं मनीषाः सर्वं मनीषाः ओम भूतलिंगाय नमः। ओम हिरण्याय नमः। ओम हिरण्यलिंगाय नमः। ओम सुवर्णाय नमः। ओम सुवर्णलिंगाय नमः। ओम दिव्याय नमः। ओम दिव्यलिंगाय नमः। ओम भवाय नमः। ओम भवलिंगाय नमः। ओम शर्वाय नमः। ओम शर्वलिंगाय नमः। ओम शिवाय नमः। ओम शिवलिंगाय नमः। ओम ज्वलाय नमः। ओम ज्वललिंगाय नमः। ओम आत्माय नमः। ओम आत्मलिंगाय नमः। ओम परमाय नमः। ओम परमलिंगाय नमः। ओम भवाय देवाय नमः। ओम शर्वाय देवाय नमः। ओम ईशानाय देवाय नमः। ओम पशुपते देवस्य पत्न्यै नमः। ओम रुद्रस्य देवस्य पत्न्यै नमः। ओम उग्रस्य देवस्य पत्न्यै नमः। ओम भीमस्य देवस्य पत्न्यै नमः। ओम महादेवाय नमः। सर्वमाग्रामयामि। ओम ह्रीं नमः शिवाय। ओम नमः शिवाय नमः। नैवेद्यं निवेदयामि। घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते।
विघ्नेश्वराय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। नमस्कार सर्वात्मका सर्वं श्री महादेवी समेत महादेवाय नमः। सुप्रीता सुप्रसन्ना वरदा भवन्तु शिव अग्निहोत्र ओम नगर्मणा प्रजयाधनेन त्यागेनेके अमृतत्वमानसो परेण नागर्निहितं गुहायां विभ्राजयजजयो पृच्छन्ति वेदान्तविज्ञानसुनिश्चितार्थाः संन्यासयोगाजते शुद्धतत्त्वाः ते ब्रह्मलोके च परान्तकाले सबोधमिदपुण्डरीकं परमजगद्गुरुकं तत्राविदग्धं गगनं विलोकस्तस्मिन्निदं तत्सर्वादिव्यम् यो वेदादौ स्वप्रोक्तो वेदान्ते च प्रतिष्ठितः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। आशिष्यशाना वृषभो नयस्य तदिन्द्रेण चेतसः ध्वंसितो नरकिशोस्तेन कृष्णाय गणेन सकलं सुषजश्चोपामादिष्टगोवित अभिगोत्राणि सहसा गाहमानो धायो वीरश्चरन्त्यन्तः यस्य वनप्रथनाषाढयुजोऽस्माकं धेनावतप्रयिषु तान्यतत्पनां मामकानां महागुंसे मर्माभिदे वर्मविच्चादयामि सोमस्वारायामृतेनाभिवत्ताम् रत्नालंकृत सर्वांगिने नमः रत्नमोदये नमः तस्य प्रकृतिरेण परस्य महेश्वरः। ओम निश्रेष्ठं महातेजं मौनमुद्राविभूषणं पूर्णानन्दं प्रणमामि निर्मलज्ञानविधये ओंकारं नित्यं ध्यायन्ति योगिनः रामजन्मोत्तमस्तस्मै ओंकाराय नमो नमः। ओम गणनारायणाय नमः प्रीत्यर्थम् अम्मा अंदरू కూడా నమస్కారం చెప్పండి మా सर्वेषां मम कुटुंब वर्गाणां क्षेम स्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं ओम
ఏకదంతాయ విద్మహే నాథినే జగదాయ శ్రీవరణోత్రయే నమో నమః. గణాధిపతయే నమః. మంగళవిహానందరజాయ वक्रतुण्डाय विद्महे वक्रतुण्डाय धीमहि प्रचोदयात् विद्महे गुरुरूपाय धीमहि महागणाधिपतये नमः प्रार्थनामस्कारं ध्यायामि गणपतये नमः वन्दयामि गणपतये नमः संबोधयामि गणपतये नमः भक्तिहीनं गणाधिपाय पूजनं मया देव परिपूर्णं ददातु अनेन महागणाधिपति पूजनेन च भगवान् सुप्रीता सुप्रसन्ना वरदा भवन्तु महागणपति प्रदानं जरदा गृह्णामि सर्ववरदाये शतमोनादराङ्कुरा सर्वं हरदमे नामन्दोर्वादत्वप्राणाचैनी అందరూ కూడా గురువుని మనసులో ప్రార్థన చేసుకోండి. మా గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. సదానంద అహం వందే సదానంద సంయుతం శ్రీకృష్ణానంద పర్యాప్తం శారదా క్షేత్ర సుస్థితం. ఓం నమో భగవతే వ్యాసదేవాయ నమః. ధ్యాయామి నమః. చెప్పి చెప్పమన్నాను. తప్పకుండా చేయండి అన్నాను. వేద యాగం చేసే ముందు వ్యాస విగ్రహ ప్రతిష్ఠ చేసి వేద యాగం చేయాలని. ఓకే అదేవిధంగా వచ్చే సంవత్సరానికి మనము గురువారం సంకల్పించినటువంటి భాగంగా 2 ఏళ్ల తర్వాత ఈ క్షేత్రంలో నైమిషారణ్యంలో జరగబోయేటువంటి వేదయాగంలో వ్యాస మహర్షి యొక్క విగ్రహ ప్రతిష్టా కార్యక్రమం జరుగుతుంది. అదేవిధంగా వచ్చే సంవత్సరానికి మన అందరం కూడా శిష్యులందరూ కూడా కలుపుకొని వ్యాస పూజ గురువుల పూజ చేసుకునేదానికి ఇదే విధంగానే వ్యాసుల వారి ఉత్సవ విగ్రహం తయారు చేసుకోవడానికి అందరూ కూడా సేవలో పాల్గొనవలసింది. వచ్చే సంవత్సరం మనందరం కూడా ఎక్కడికి వచ్చినా సరే మనమే వ్యాస భగవాన్ని తీసుకొని గురువు గారితో పాటు తీసుకువెళ్ళడానికి అనుకూలంగా అందరము గురు సేవ చేసుకుంటాం. పాద్యం సమర్పయామి. ఆచమనీయం సమర్పయామి. వర్గం సమర్పయామి. ద్వాదకేన స్నాపయామి. ఓం మా పౌరిష్టామయ భవస్థానోగ్యేరధాతనం యోగం యచ్చభవ్యం నామృతస్యేషానః ఏతావానస్య మహిమా ధ్యాయానుష్ఠపౌరుషః సోమస్య విశ్వభూతాని ద్వాదస్యామృతం దివే లోకధిపౌరుషः ప్రాప్తోమత్యరిచ్యత పశ్చాద్భో విమతో పునః పురుషేణ అభిషా గ్రామ్యాశ్చయే
महिमानः सजन्ते पूर्वे साध्याः सन्ति देवाः सम्प्रोतः पृथिव्यैरसाच्चा विश्वकर्मणः सर्वर्तमादि सत्पष्टाभिदगद्रूपमेति तत्पुरुषस्य विश्वमायानमग्रे याहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्नारायमानो बहुधा विजायते यस्य धीराः परिणानन्ति योनिम् पदमिच्छन्ति वेदसा यो देवेभ्यो आगपति यो देवानां पुरोहितः यो देवेभ्यो जातः नमो लोकाय विष्णवे ब्रह्मविदये वासिष्ठाय नमो नमः विकाराय शुद्धाय नित्याय परमात्मने एकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण निर्मलं सारवन्तः नमस्तस्मै विष्णवे प्रभविष्णवे नमो विष्णवे प्रभविष्णवे पुष्पादशसलोत्थितः तमेव चाते नित्यं भक्त्या वृषमव्ययम् ध्यायस्वर्णमस्यं जयमानस्तमेव च अनादिनदनं विष्णुं सर्वलोकमहेश्वरं सर्वभक्तादिको भवेरन्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं मोहनारं महद्भूतं सर्वभूतोत्तमं केशवे सर्वधर्माणां धर्मादिगतमामतः यद्भक्त्या पुण्डरे नाम्नां सहस्रस्य वेदव्यासो महामुनिः देवो भगवान् देवकीसुतः स्वल्पवापेनं शक्तिर्देवकीनन्दनः कृष्णं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्नं नमामि पुरुषोत्तमम् अस्य श्रीकृष्णार्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः विष्णुस्कन्दः महाविष्णुः परमात्मा सर्वविद्वान् विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः कुंभो विशुद्धात्मा विशोदनः प्रद्युम्नामितविक्रमः शूरजनेश्वरः केशभक्तेतिहा हरिः कामदेवः कामपालः कामीकान्तकृतागमः विष्णुर्वेदानन्दो धनञ्जयः अनेकमात्रव्यक्तः
नमः तपोनिधये नमः ॐ नमो भगवते वेदव्यासाय नमः वीरभासाय नमः ॐ नमो भगवते वेदव्यासाय नमः नवनारायणाय नमः ॐ नमो भगवते वेदव्यासाय नमः नारायणाय नमः ॐ नमो भगवते वेदव्यासाय नमः ॐ नमो भगवते वेदव्यासाय नमः सारवक्षसे नमः ॐ नमो भगवते वेदव्यासाय नमः कुचिवाससे नमः ॐ नमो भगवते वेदव्यासाय नमः भगवते वेदव्यासाय नमः रामशोभिताय नमः ॐ नमो भगवते वेदव्यासाय नमः महायोगिने नमः ॐ नमो भगवते वेदव्यासाय नमः महामतये नमः ॐ नमो भगवते वेदव्यासाय नमः भक्तिधाराधराय नमः ॐ नमो भगवते वेदव्यासाय नमः विभवे नमः ॐ नमो भगवते वेदव्यासाय नमः श्रीमते नमः ॐ नमो भगवते वेदव्यासाय नमः ब्रह्मपुत्रप्रबोधिताय नमः ॐ नमो भगवते वेदव्यासाय नमः ऋषिकोपनिधये नमः ॐ नमो भगवते वेदव्यासाय नमः पंचमतीसुताय नमः ॐ नमो भगवते वेदव्यासाय नमः ॐ नमो भगवते परमलिंगाय नमः भवाय देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः देवाय नमः रुद्राय देवाय नमः रुद्राय देवाय नमः भीमाय देवाय नमः महादेवाय नमः भवस्य देवस्य वज्ञै नमः सर्वस्य देवस्य वज्ञै नमः ईशानस्य देवस्य वज्ञै नमः देवस्य वज्ञै नमः रुद्रस्य देवस्य वज्ञै नमः रुद्रस्य देवस्य वज्ञै नमः भीमस्य देवस्य वज्ञै नमः महादेवस्य वज्ञै नमः ॐ नमो भगवते वेदव्यासाय नमः ॐ वामनाय नमः नीलराय नमः ॐ ऋषिकेशाय नमः रत्नाभाय नमः दामोदराय नमः वेंकटराय नमः ॐ वासुदेवाय नमः स्वाहा ॐ समाय स्वाहा ॐ ब्रह्मणे स्वाहा श्री विष्णु स्वरूप श्री वेदव्यासाय नमः नानाफल नैवेद्यं निवेदयामि अतिः भगवो ब्रह्मेति अन्नं प्राणं चक्षुष्मात्रं मनो वाचमिति इमानि जायन्ते जीवन्ते प्रयन्त्यधिकं विसन्देति ब्रह्मेति
आयतोषयामि स्वानारोहयामि आराधनेन भगवान् सर्वात्मकः सर्वं श्री महाविष्णुस्वरूप वेदव्यास देवता सुप्रीता सुप्रसन्ना वरदा भवतु सर्वं सगुणमस्तु शुभं भवतु। జగదోం తగదగిటదోం తగదగిటదోం